मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातस्त्वदनुसरणं क्लेशहरणं विधिरज्ञानेन द्रविडविरहेरालसतया विधेयासक्तत्वा तव चरणयोर्याच्युतिर्भूत् तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत कवचिदपि कुमाता न भवति। पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरला परं तेषां मध्ये विरलतरलोऽहं तव सुता मदीयोऽयं त्याग समुचितमिदं नो तव शिवे कुपुत्रो जायेत कवचिदपि कुमाता न भवति। जगन्मातर्मातस्तव चरणसेवा न रचिता न वा दत्तं देवी द्रविणमपि भूयास्तव मया तथापि त्वं स्नेहं मयि निरूपं यत् प्रकुरुषे कुपुत्रो जायेत कवचिदपि कुमाता न भवति। परित्यक्ता देवा विविधविधिसेवा कुलतया मया पञ्चाशीते रधिकमपनीते तु वयसि इदानीं चेन्मातस्तव यदि कृपा नापि भविता निरालम्बो लम्बो दरजननि कं यामि शरणं। शपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्को रङ्को विहरति चिरं कोटिकनके तवापणे कणे विशति मनुवर्णे फलमिदं जनः को जानीते जननि जपनीयं जपविधो। चिताभस्मालेपो गरलमसनं दिक्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपति कपालीभूतेशो भजति जगदीशेकपदवी। भवानी त्वत्पाणि ग्रहणपरिपाटी फलमिदं न मोक्षस्याकाङ्क्षा भवविभववक्षापि च न मे न विज्ञानापेक्षा शशिमुखि सुखेच्छापि न पुनः अतस्त्वां सन्न्याचे जननि जननं यातु मम वे। मृदानि रुद्राणि। शिव शिव भवानीति जपता नाराधितासि विधिना विधिधोपचारे। किं रुक्षचिन्तनपरेण कृतं वचोभिः श्यामे तमेव यदि किञ्चन्मय्यनाथे। दस्ये कृपामुचितमम्ब परं तवेव आपशुमग्नस्मरणं त्वदीयं करोमि दुर्गे करुणाणवेशी। नैतच्छथत्वं मम भावयेता क्षुधा तृषार्ता जननी स्मरन्ति। जगदम्बिचित्रमन्त्र किं परिपूर्णा करुणास्ति चिन्मयी। अपराधपरम्परावृतं नहि माता समुपेक्षते सुतं। मत्समः पातकी नास्ति पापघ्नी त्वसमानहि। एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु। हर हर महादेव।